ओम गम गणपतये नमः श्री बाला त्रिपुरसुंदरी परदेवताये नमो नमः हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्द्येयङ्गामस्त्वं पुरुषाणम् अश्वपूर्वां रथमज्जां हस्तिनाथप्रबोधिनीं श्रियं देवी मोहपये श्रीर्मा देवी शताम् कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम् इवोपये श्रियं चन्द्रां प्रभासामिषसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीमेन स्थितां तां वृणे आदित्यवर्णे तपसो विजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायास्त बाह्य अलक्ष्मीः उपैतु मां देवसखः